सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। इदानीं सुषुप्त्यवस्थायां जीवाभावप्रसङ्गः प्रत्याख्यातः। तदा च अन्तःकरणस्य लये अपि तत्संस्कारेण अवच्छेदात् न जीवाभावप्रसङ्गः न वा सार्वज्ञापत्तिः। ईशाभेदप्रतिपादनं च शरीरेन्द्रियाद्यभिमानरहितत्वेन उपचारात्। यदि सुषुप्तौ जीवः अस्ति तर्हि जीवस्य ईश्वरेण ऐक्यप्रतिपादनं कथं संगच्छते इति चेत् सुषुप्तौ जीवस्य ईश्वरेण सह ऐक्यप्रतिपादनम् उपचारमात्रं भवति। तत्र वस्तुतः ऐक्यं भवतीति नार्थः। सुषुप्तौ अपि संस्काररूपेण जीवस्य उपाधिस्तिष्ठति। तस्मात् सुषुप्तौ अपि जीवस्य जीवत्वम् अव्याकृतरूपेण तिष्ठति, कारणरूपेण तिष्ठति। तस्मात् तत्रापि जीवेश्वरयोः अभेदः नास्ति, वस्तुतः अभेदो नास्ति। एवं सति शास्त्रेषु क्वचित् सुषुप्त्यवस्थायां जीवः ईश्वरेण अभिन्नो भवति इत्ययमर्थः क्वचित् दृश्यते। तत् कथमुपपद्यते इति चेत् तत्तु उपचारमात्रम् इत्युच्यते। मुख्यया वृत्त्या ऐक्यं नास्ति, किन्तु उपचारेण ऐक्यं वर्तते। इत्युक्ते ऐक्यवत् भवति इत्यभिप्रायः। उपचारेण ऐक्यं भवति इत्यर्थः। कथम् इति चेत् तस्याम् अवस्थायां शरीरेन्द्रियाद्यभिमानरहितत्वेन, सुषुप्त्यवस्थायां शरीरेन्द्रियाद्यभिमानः नास्ति। शरीरेन्द्रियाद्यभिमानाभावात्
तत्र जीवत्वं न अनुभूयते। यद्यपि कारणरूपेण तिष्ठति, जीवत्वं वा संसारित्वं वा कारणरूपेण तत्रापि तिष्ठति, तथापि तस्याम् अवस्थायां जीवस्य जीवत्वं न अनुभूयते। कुतः? शरीरेन्द्रियाभिमानाभावात्। यदा शरीरेन्द्रियाभिमानो वर्तते तदैव जीवस्य जीवत्वं व्यक्तम् अनुभूयते। किन्तु सुषुप्त्यवस्थायाम् अभिमानाभावात् जीवत्वं न अनुभूयते इत्यतः जीवस्य ईश्वराभिन्नत्वम् उपचारेण उच्यते। इदानीं किञ्चित् अन्यत् चोद्यं वर्तते। सिद्धान्तिना प्रमातॄणाम्, अत्र जीवः इत्युक्तं, जीवः इत्युक्ते प्रमाता, प्रमाता एव जीवः इत्युच्यते। प्रमातॄणाम् अनेकत्वं स्वीकृतं सिद्धान्ते। प्रमातारः अनेके सन्ति। कस्माद् अनेके प्रमातारः स्वीक्रियन्ते इति चेत् प्रतिकर्मव्यवस्था सिद्ध्यर्थं। यथा मया अनुभूयमानं सुखं वा दुःखं वा मयैव अनुभूयते, अन्येन नानुभूयते इत्येतत् कथं सिद्ध्यति? तच्च उपपादनार्थं प्रमातारः अनेके भिन्नाः इति स्वीकार्यं भवति। सिद्धान्ते प्रमातॄणाम् अनेकत्वं स्वीक्रियते। इत्युक्ते प्रत्यन्तःकरणं प्रमातॄणां भिन्नत्वं स्वीक्रियते। किन्तु साक्षी एकः एव इति सिद्धान्तः। साक्षी एकः एव, सर्वेषु उपाधिषु एकः एव साक्षी वर्तते इति सिद्धान्तः। तत्र अयं प्रश्नः क्रियते, यदि प्रमातारः अनेके सन्ति तर्हि साक्षिणः अपि अनेके कुतो न भवेयुः? साक्षिणः अपि अनेकत्वं कुतो नाङ्गीक्रियते? प्रत्युपाधिसाक्षिभेदः कुतो नाङ्गीक्रियते? प्रत्यन्तःकरणं साक्षिभेदः कुतो नाङ्गीक्रियते? यथा प्रत्यन्तःकरणं प्रमातृभेदः स्वीक्रियते, तथैव प्रत्यन्तःकरणं साक्षिभेदोऽपि कुतो न स्वीक्रियते इति प्रश्नः। तत्र वयमित्थं समादध्मः। प्रमातृभेदः कुतः अङ्गीक्रियते इति चेत् तत्र उपाधिभेदो वर्तते। अन्तःकरणं प्रमातुः उपाधिः इत्युक्ते अन्तःकरणोपहितं चैतन्यं प्रमाता। अन्तःकरणोपहितं चैतन्यं प्रमाता भवति। यस्माद् अन्तःकरणानां नानात्वं वर्तते
तस्मात् प्रमातॄणामपि नानात्वम् अस्ति इति प्रमातॄणां भिन्नत्वम् अस्माभिः स्वीकर्तव्यं भवति, स्वीक्रियते। प्रत्यन्तःकरणं प्रमातृभेदः। कुतः? अंतःकरणम् एव प्रमातुः उपाधिः। अंतःकरणोपहितं चैतन्यम् एव प्रमाता इत्युच्यते। तस्मात् एतदन्तःकरणोपहितं चैतन्यम् एकः प्रमाता भवति, अन्यदन्तःकरणोपहितं चैतन्यम् अन्यः प्रमाता भवति इति प्रमातॄणां भेदो वर्तते। किन्तु साक्षिणः उपाधिः कः? साक्षिणः उपाधिः अविद्या। अविद्योपहितं चैतन्यम् एव अस्मिन् पक्षे सिद्धान्ते साक्षित्वेन स्वीक्रियते। एतदस्माभिः पूर्वं दृष्टम्। अविद्योपहितं चैतन्यं साक्षी इति। अंतःकरणोपहितं चैतन्यं प्रमाता, अविद्योपहितं चैतन्यं साक्षी। अविद्यायाः एकत्वात् साक्षिणः अपि एकत्वं भवति इति सिद्धान्तिनः अभिप्रायः। साक्षिणः उपाधिभूता अविद्या एका एव। अविद्यायां भेदः नास्ति, तस्मात् साक्षिणः अपि भेदः नास्ति। इदानीं अन्योपि आक्षेपो भवितुमर्हति। यथा प्रत्यन्तःकरणं कार्यभेदः अस्ति। कार्यभेदः इत्युक्ते प्रमातुः कार्यभेदः। प्रमातुः कार्यं किम्? प्रमातुः कार्यम् इत्युक्ते प्रमात्राश्रितं कार्यम् इत्यर्थः। प्रमात्राश्रितं कार्यं प्रमा एव। प्रमा एव प्रमात्राश्रितं कार्यं भवति। प्रमात्राश्रिता अंतःकरणवृत्तिः, प्रमात्राश्रिता काचिद् वृत्तिः प्रमा भवति। प्रमायां व्यवस्थासिद्ध्यर्थं प्रमातृभेदः स्वीक्रियते। यथा मम प्रमा अन्या, भवतः प्रमा अन्या इति प्रमायाः व्यवस्थासिद्ध्यर्थं प्रमातृभेदः स्वीक्रियते। तथैव साक्षिणः अपि कार्यं वर्तते। साक्ष्याश्रितम् अपि किञ्चित् कार्यं वर्तते। तत् किम्? अस्माभिः पूर्वं दृष्टमेव अस्ति। साक्ष्याश्रितं कार्यं संशयादिकम्। संशयः, स्मृतिः, स्मृतिसंशयविपर्ययाः साक्ष्याश्रिताः इत्येतदस्माभिः पूर्वं दृष्टम्। इत्युक्ते प्रमाभिन्नानि ज्ञानानि साक्ष्याश्रितानि इति सिद्धान्ते अभ्युपगमः। यथा प्रमात्राश्रितानां कार्याणां व्यवस्थासिद्ध्यर्थं प्रमातृभेदः स्वीकृतः अस्ति, तथैव साक्ष्याश्रितानामपि कार्याणां व्यवस्थासिद्ध्यर्थं
कुतः साक्षिणः अपि नानात्वं न स्वीक्रियताम् इति चोद्यावसरो वर्तते। तदा वयम् एवं वदामः, चैतन्यस्य भेदकत्वं कीदृशस्य उपाधेः अङ्गीक्रियते इति चेत् स्वाश्रितं कार्यं प्रति यः उपाधिः उपादानं भवति तस्य भेदे सति तस्य भेदः तदुपहितस्य चैतन्यस्य भेदको भवति। अवगम्यते किम्? अत्र कस्यचित् चैतन्यस्य भेदकः कः इति चेत् कश्चन उपाधिः एव भेदकः इति वक्तव्यं भवति। चैतन्यस्य भेदस्य सम्पादकः कः? उपाधिः। वस्तुतः चैतन्ये भेदो नास्ति, उपाधिभेदादेव चैतन्ये भेदो भवति। इदानीं कीदृशः उपाधिः चैतन्यस्य भेदको भवति इति चेत् तच्चैतन्याश्रितं यत् कार्यं वर्तते तस्य कार्यस्य उपादानभूतः उपादानकारणभूतः यः उपाधिरस्ति तस्य तादृशः उपाधिः एव चैतन्यस्य भेदको भवति। इत्युक्ते प्रमात्रचैतन्यं यदस्ति, अत्र दृष्टान्ते योजयामः। अत्र अस्मिन् दृष्टान्तेन अवगन्तुम् अवगच्छामः। यथा प्रमात्रचैतन्यं वर्तते, प्रमात्रचैतन्याश्रितं कार्यं किं? प्रमा। प्रमात्रचैतन्याश्रितं कार्यं प्रमा इत्युच्यते। तस्याः प्रमायाः उपादानं किं भवति? अन्तःकरणम्। अन्तःकरणं प्रमायाः उपादानकारणं भवति। इत्युक्ते अन्तःकरणे वर्तमानः कश्चन वृत्तिविशेषः एव प्रमा इत्युच्यते। कश्चन अन्तःकरणवृत्तिविशेषः प्रमा इत्युच्यते। इत्युक्ते प्रमायाः उपादानम् अन्तःकरणम् इत्यायाति। तस्मात् अन्तःकरणं प्रमात्राश्रितस्य कार्यस्य उपादानं भवति। प्रमात्राश्रितस्य कार्यस्य उपादानं भवति अन्तःकरणम्। एतदन्तःकरणं प्रमातुः भेदकं भवति। प्रमातुः उपाधिर्भवति। तादृशस्य उपाधेः भेदः प्रमातुः भेदस्य प्रयोजको भवति। इत्युक्ते प्रमायाः उपादाने भेदः अस्ति।
तत् उपादानं प्रमातुः उपाधिर्भवति, तस्मात् प्रमातुः अपि भेदः सम्पद्यते। एतदेव मया उक्तं। स्वाश्रितं कार्यं प्रति यत् उपादानं भवति, यत् उपादानकारणं भवति, तस्य उपादानस्य भेदः तदुपहितचैतन्यस्यापि भेदको भवति। तदुपहितस्य चैतन्यस्यापि भेदस्य प्रयोजको भवति। इति नियमः। एवम् अस्माकं नियमो वर्तते। तस्मादेव प्रमातृविषये किं भवति? प्रमातुः यः उपाधिर्वर्तते सः उपाधिः प्रमाश्रितस्य कार्यस्य उपादानं भवति। प्रमाश्रितस्य कार्यस्य उपादानभूतस्य अन्तःकरणस्य भेदो वर्तते। तस्मात् प्रमायाः अपि भेदः, तस्मात् प्रमातुः अपि भेदः अस्माभिरङ्गीक्रियते इति अत्र नियमः युज्यते। किन्तु साक्षिणः विषये तथा न भवति। इत्युक्ते साक्ष्याश्रितं यत् कार्यं वर्तते तस्य उपादाने भेदः नास्ति। यथा प्रमातुः प्रमात्राश्रिते कार्ये यत् उपादानं तस्मिन् भेदः अस्ति, अन्तःकरणे भेदः अस्ति, तस्मात् प्रमातुः अपि भेदः अङ्गीकार्यो भवति। किन्तु तद्वैलक्षण्येन साक्ष्याश्रितं यत् कार्यं वर्तते तत्प्रति यत् उपादानं वर्तते तस्मिन् भेदः नास्ति। तस्य उपादानं किं? साक्ष्याश्रितं कार्यं प्रति उपादानं किं? अविद्या। अविद्या साक्ष्याश्रितं कार्यं प्रति उपादानं भवति। तस्मिन् उपादाने भेदः नास्ति। एका एव अविद्या अस्ति। अत्र सिद्धान्ते एकैव अविद्या स्वीकृता अस्ति, तस्मात् तत्र भेदः नास्ति। तस्मादेव साक्षिणि अपि भेदः नाभ्युपगम्यते। साक्ष्याश्रितस्य कार्यस्य इत्युक्ते स्मृत्यादीनां, साक्ष्याश्रितानां स्मृत्यादीनां कार्याणां यत् उपादानं वर्तते तत्र भेदः नास्ति। तस्मात् साक्षिणि अपि भेदः नास्ति। इत्यभिप्रायः। एवं सति पूर्वपक्षी भूयोपि पृच्छति यद्यपि तत्र अविद्यायाः भेदः नास्ति, किन्तु संस्काराणां भेदः अस्ति खलु। यद्यपि अविद्यायां भेदः नास्ति, तथापि संस्काराणां भेदः अस्ति। संस्काराणामित्युक्ते स्मृत्यादीनां हेतुभूतानां संस्काराणां भेदः अस्ति। यथा मम स्मृतेः हेतुभूतः संस्कारः अन्यः,
भवतः स्मृतेर्हेतुभूतः संस्कारः अन्यः इति संस्कारस्य भेदः अस्ति। अयं संस्कारभेदः साक्षिभेदस्य प्रयोजकः कुतो न भवति इति चोद्यस्यावसरो वर्तते। तत्र वयं ब्रूमः स्मृत्यादीनां प्रति संस्कारस्य उपादानत्वं नास्ति। संस्कारः स्मृत्यादीनां प्रति निमित्तं भवति, निमित्तकारणं भवति, न तु उपादानकारणम्। तस्मात् तस्य भेदप्रयोजकत्वं नास्ति। यद्यपि संस्काराः भिन्नाः सन्ति तथापि तेषाम् उपादानत्वाभावात् तेषां साक्षिणः भेदकत्वं नास्ति। साक्षिणः भेदः कथं सम्पद्यते, कदा सम्पद्येत इति चेत् यदि स्मृत्यादीनां प्रति उपादानस्य भेदः अस्ति तदैव साक्षिणः भेदो वक्तुं शक्यते। किन्तु स्मृत्यादीनाम् उपादाने भेदः नास्ति, निमित्तकारणमात्रे भेदः अस्ति। तस्मात् साक्षिणि भेदः नाभ्युपगन्तुं शक्यते। किन्तु प्रमातुः प्रमात्राश्रितस्य कार्यस्य यद् उपादानं वर्तते तस्मिन् भेदः अस्ति इति कृत्वा प्रमातुः भेदः अपेक्षितो वर्तते इति व्यवस्था क्रियते। तत्संस्कारस्य च निमित्तकारणत्वेन तत्संस्कारस्य इत्युक्ते स्मृत्यादीनां यः संस्कारो वर्तते, स्मृत्यादीनां हेतुभूतः जीवस्य यः संस्कारो वर्तते तस्य संस्कारस्य निमित्तकारणत्वेन अयं संस्कारः निमित्तकारणमात्रं भवति, न तु उपादानं। संस्कारस्य उपादानकोटौ प्रवेशो नास्ति। तस्मात् साक्ष्याश्रितकार्योपादानकोटौ अप्रवेशात् साक्ष्याश्रितकार्यं, साक्ष्याश्रितं यत् कार्यं वर्तते स्मृत्यादिकं, तेषाम् उपादानकोटौ, तेषाम् उपादानत्वेन संस्काराणां प्रवेशः नास्ति। इत्युक्ते उपादानत्वं तेषां नास्ति इत्यभिप्रायः। उपादानकोटौ तेषां प्रवेशः नास्ति इत्युक्ते उपादानत्वं तैर्न प्राप्यते इत्यभिप्रायः। तस्मात् न तद्भेदे अपि साक्षिभेदः, तद्भेदे अपि इत्युक्ते प्रमात्रभेदे सत्यपि, न प्रमात्रभेदे न संस्कारभेदे सत्यपि साक्षिभेदः नास्ति। किन्तु प्रमातुः भेदः अस्ति। कथं? जागरणे तु अन्तःकरणस्य प्रमात्राश्रितकार्योपादानकोटौ प्रवेशात् तद्भेदेन प्रमातृभेद एव। जागरणे तु जाग्रदवस्थायाम् अन्तःकरणस्य प्रमात्राश्रितकार्योपादानकोटौ प्रवेशात् प्रमात्राश्रितं यत् कार्यं वर्तते तत्प्रति उपादानत्वं
कस्य वर्तते? अंतःकरणस्य वर्तते। तस्मात् तद्भेदेन प्रमातृभेदः एव। तद्भेदेन इत्युक्ते अंतःकरणभेदेन प्रमातृभेदः वर्तते। प्रमातृभेदः एव। तस्मात् यद्यपि प्रमातृभेदः अस्ति तथापि साक्षिणः एकत्वं सिद्धान्ते स्वीक्रियते। इदानीं साक्षिण एव च अधिकोपाधिविशिष्टस्य प्रमातृत्वात् न प्रतिसन्धानानुपपत्तिरिति। इदानीम् अन्यः कश्चन संशयः सिद्धान्ते प्रमातृचैतन्यम् अन्यत् साक्षिचैतन्यम् अन्यत् इत्युक्तं प्रतीयते। कुतः? तत्र उपाधिभेदो वर्तते। साक्षिचैतन्यम् इत्युक्ते अविद्योपहितं चैतन्यं, प्रमातृचैतन्यम् इत्युक्ते अंतःकरणोपहितं चैतन्यम् इति साक्षिचैतन्यस्य प्रमातृचैतन्यस्य च भेदः अभिहितो भवति। एवं सति एतच्चोद्यम् अत्र प्रमातृचैतन्यम् इत्युक्ते प्रमायाः आश्रयो भवति। प्रमायाः आश्रयः प्रमातृचैतन्यम् इत्युक्ते यदि मया अद्य कश्चन देवदत्तः दृश्यते तदा देवदत्तस्य प्रमा भवति। देवदत्तस्य प्रमायाः आश्रयः कः? प्रमातृचैतन्यम्। किन्तु तत्प्रमाजनितेन संस्कारेण श्वः देवदत्तस्य स्मृतिर्भवति। यदा स्मृतिर्भवति तस्याः स्मृतेराश्रयः कः? साक्षिचैतन्यम्। स्मृतेः आश्रयभूतं चैतन्यं साक्षिचैतन्यम्। प्रमातुः आश्रयभूतं चैतन्यं प्रमातृचैतन्यम्। न प्रमातुः न, प्रमायाः आश्रयभूतं चैतन्यं प्रमातृचैतन्यम् इत्यभ्युपगमः। एवं सति प्रमायाः तज्जनितायाः स्मृतेश्च भिन्नाश्रयत्वं स्यात् इति दोषः शङ्क्यते। तत्तु न उपपद्यते। एकेन देवदत्तः दृश्यते अन्येन स्मर्यते इत्येतत् कथम् उपपद्यते? प्रमायाः तज्जनितस्मृतेश्च भिन्नाश्रयत्वं दोषः अस्ति इति शङ्का। कथं भिन्नाश्रयत्वं भवितुमर्हति इति। यथा मया कश्चन दृश्यते भवता स्मर्यते इति तु न भवति खलु। इयं भिन्नाश्रयत्वशङ्का एवं परिह्रियते। कथं? यद्यपि उपाधिदृष्ट्या साक्षिचैतन्यम् अन्यत् प्रमातृचैतन्यम् अन्यत् इत्युच्यते, तथापि वस्तुतः तयोर्भेदो नास्ति। साक्षिणः एव च अधिकोपाधिविशिष्टस्य प्रमातृत्वात् साक्षी एव
अधिकोपाधिविशिष्टः सन् प्रमाता भवति। इत्युक्ते केवलाविद्योपाधिविशिष्टः साक्षी भवति। केवला अविद्या यदा उपाधिर्भवति, अविद्योपहितः सन् साक्षी भवति, किन्तु तस्यामेव अविद्यायां यदा अंतःकरणं जायते, अंतःकरणस्यापि कारणम् अविद्या एव, तस्मात् तस्यामेव अविद्यायां कार्यत्वेन अंतःकरणं व्याकृतं भवति। तस्मात् यदा अंतःकरणं वर्तते तदापि तत्र अविद्या अस्त्येव। तस्य कारणभूता अविद्या तदापि तिष्ठति। तस्मात् साक्षिणः एव अधिकोपाधिविशिष्टस्य प्रमातृत्वात्, प्रमाता नाम साक्षिणः अत्यन्तं विलक्षणः न, साक्षी एव यदा अंतःकरणोपाधिविशिष्टो भवति तदा प्रमाता भवति। इत्युक्ते प्रमाता साक्षी एव। तस्मात् न प्रतिसन्धानानुपपत्तिः, प्रतिसन्धानानुपपत्तिर्नास्ति। प्रतिसन्धानम् इत्युक्ते स्मरणं। प्रमात्रादृष्टस्य साक्षिणा स्मरणानुपपत्तिः न भवितुमर्हति। कुतः? पूर्वं यः प्रमातृरूपेण वर्तते सः वस्तुतः साक्षी एव। साक्षी एव यदा अंतःकरणोपहितो भवति, अंतःकरणविशिष्टो भवति, तदा सः प्रमाता इत्युच्यते। तस्मात् तत्र स्मृति प्रमयोः भिन्नाश्रयत्वदोषः नास्ति। इदानीं वार्तिककारोक्तं साक्ष्यैक्यं संगृह्यते। प्रस्तूयते। मातृमानप्रभेदेऽपि प्रतिदेहं न भिद्यते, साक्षी बाह्यार्थवद्यस्मात् स आत्मेत्युच्यते ततः। व्यभिचारो मिथो यद्वत् प्रमात्रादेस्वसाक्षिकः, सर्वमात्राद्यभावार्थसाक्षित्वान्न तथात्मनः। अत्र एतश्लोकद्वयं बृहदारण्यकोपनिषद्वार्तिकादुद्धृतं वर्तते। मातृमानप्रभेदेऽपि प्रतिदेहं न भिद्यते साक्षी। यस्मात् प्रतिदेहं मातृमानप्रभेदे अपि, मातृ इत्युक्ते प्रमातृ, मानम् इत्युक्ते प्रमा, प्रमातृप्रमाणां प्रमातृप्रमादीनां प्रतिदेहे भेदः अस्ति। प्रतिदेहं प्रमातृभेदः, प्रमायाः अपि भेदः अस्ति। मम प्रमा भवत्प्रमातः भिन्ना भवति। तथापि साक्षी बाह्यार्थवत् न भिद्यते। साक्षी बाह्यार्थवत्
बाह्यार्थवदिति व्यतिरेकदृष्टान्तः। यथा बाह्यार्थः भिद्यते तथा साक्षी न भिद्यते, ततः सः आत्मा इत्युच्यते, ततः सः साक्षी एव आत्मा इत्युच्यते। अन्यत् सर्वं भिद्यते किन्तु साक्षी न भिद्यते। साक्षी तु सर्वदा सर्वत्र एकरूप एव भवति, तस्मात् सः साक्षी एव आत्मा इत्युच्यते। व्यभिचारो मिथो यद्वत् प्रमात्रादे स्वसाक्षिकः। यद्वत् यथा प्रमात्रादेः मिथः व्यभिचारः। प्रमात्रादेः इत्युक्ते प्रमात्र प्रमाणादीनां मिथो व्यभिचारः। एकस्मादन्यद्भिन्नम् इत्ययं व्यभिचारः। कदाचित् प्रमाता अस्ति, कदाचित् नास्ति। कदाचित् प्रमाता दृश्यते, कदाचित् प्रमाता न दृश्यते सुषुप्त्यादिषु। एवं प्रमातुः व्यभिचारो वर्तते। तथैव प्रमाणस्यापि व्यभिचारो वर्तते, प्रमायाः अपि व्यभिचारो वर्तते। कदाचिदस्ति कदाचिन्नास्ति इति। अयं व्यभिचारः स्वसाक्षिको भवति। प्रमातुः गमनागमनस्य साक्षी कः? आत्मा एव भवति। आत्मा यः साक्षी इत्युच्यते सः एव प्रमातुः सत्तां प्रमातुः अभावं च अवगच्छति। सर्वमात्राद्यभावार्थसाक्षित्वात् अयं साक्षी अयम् आत्मा अभावार्थसाक्षित्वात् सर्वमात्रादि अभावानां साक्षी भवति। प्रमात्रादीनाम् अभावस्य अयं साक्षी भवति। तस्मात् न तथा आत्मनः। तस्मात् यथा प्रमात्रादीनां भेदो वर्तते तथा आत्मनः भेदः नास्ति। इत्युक्ते प्रमात्रादीनां भेदस्यापि अयमेव साक्षी भवति। यः साक्षी प्रमात्रादीनां भेदस्यापि साक्षी भवति तस्यैव भेदः केनचित् वक्तुं न शक्यते। कुतः? सः भेदस्यापि साक्षी वर्तते। इति वार्तिककारपादैः व्यवहारदशायामपि साक्षिभेदनिराकरणात्। एवं वार्तिककारपादैः सुरेश्वराचार्यैः व्यवहारदशायामपि न केवलं सुषुप्तौ अपि तु व्यवहारदशायामपि जाग्रद्दशायामपि साक्षिभेदनिराकरणात् साक्षिभेदः निराकृतो वर्तते। तस्मात् सुषुप्तौ यदा व्यवहारदशायामपि साक्षिभेदो नास्ति तर्हि सुषुप्तौ कथं साक्षिभेदो वक्तुं शक्यते? सुषुप्तौ तद्भेदकल्पनं केषाञ्चित् व्यामोह एव इत्यवधेयम्। केचन जनाः सुषुप्तौ अपि साक्षिभेदं कल्पयन्ति, किन्तु तादृशं कल्पनं
व्यामोहमात्रं सुषुप्तौ तद्भेदकल्पनं साक्षिभेदकल्पनं केषाञ्चित् सिद्धान्तैकदेशिनामेव अस्मादृशानामेव केषाञ्चित् व्यामोहः एव मोहः एव अज्ञानमेव इति अवधेयम्। एवम् अस्माभिः अवगन्तव्यम्। एवं साक्षिभेदः निराकृतो भवति। इदानीम् अन्यच्चोद्यं, ननु दुःखमहमस्वाप्सम् इति कस्यचित् कदाचित् परामर्शात् सुषुप्तौ दुःखानुभवोऽप्यस्तु। सुषुप्तिविषये एव चिन्ता प्रवर्तते। प्रायः सर्वेषाम् अनुभवो भवति सुखमहमस्वाप्सम् इति। यदा सुषुप्तेः जागृमः तदा अस्माकम् ईदृशः अनुभवो भवति सुखमहमस्वाप्सम् इति। किन्तु केषाञ्चित् कदाचित् दुःखम् अहमस्वाप्सम् इत्यप्यनुभवः अस्ति। अद्य अहं दुःखमस्वाप्सम्। सुषुप्तौ सुखं न प्राप्तं किन्तु दुःखमेव प्राप्तम् इति केषाञ्चित् सुप्तादुत्थितानाम् अनुभवः दृश्यते। दुःखम् अहमस्वाप्सम् इति कस्यचित् कदाचित् परामर्शात्। प्रायः ईदृशः परामर्शो न भवति, कस्यचित् कदाचित् भवति। तस्मात् सुषुप्तौ दुःखानुभवः अप्यस्तु। यथा सुखानुभवः सुषुप्तौ स्वीक्रियते तथैव दुःखानुभवः अप्यस्तु इति चोद्यम्, इति आक्षेपः। तदा वयं ब्रूमः न एवं न। अत्र पक्षद्वयेन अस्य चोद्यस्य परिहारः क्रियते। एकः पक्षः सुषुप्तौ दुःखं नास्तीत्येव अभ्युपेत्य एकः पक्षः, प्रथमः पक्षः। तदेव इदानीमुच्यते। तदानीं दुःखसामग्रीविरहेण, तदानीम् इत्युक्ते सुषुप्त्यवस्थायां दुःखसामग्री नास्ति, दुःखस्य किमपि कारणं नास्ति। यदि किञ्चित् कार्यमपेक्षितं तदर्थं सामग्री अपेक्षिता भवति, कारणसामग्री अपेक्षिता भवति। किन्तु सुषुप्त्यवस्थायां दुःखजनकं किमपि कारणं नास्ति, न तत्र विषयाः सन्ति। दुःखं कदा भवति? यदा कश्चित् विषयः अस्ति, कस्यचित् अनिष्टः विषयः वा विषयस्य अनुभवः वा भवति, तदैव दुःखं प्राप्यते। किन्तु सुषुप्तौ विषयानुभवः एव नास्ति इति कृत्वा तत्र दुःखसामग्री नास्ति। एवं सति कथं दुःखम् उत्पद्यते? तत्र दुःखस्य कापि प्रसक्तिर्नास्ति। तस्मात् सुषुप्तौ दुःखं नानुभूयते। सुषुप्तौ तु सुखमेव अनुभूयते। तदा कश्चिदेवमपि पृच्छेत्, तत्र सुखसामग्री अपि नास्ति इति। सुखसामग्री अपि नास्ति इति वक्तुं न शक्यते। कुतः? तत्र स्वरूपभूतं सुखं सर्वदा एव अस्ति। सुखं तु आत्मनः स्वरूपमेव, तत्तु सर्वदा अस्ति। सुषुप्त्यवस्थायां तस्य स्वरूपसुखस्य एव
आनन्दवृत्तौ ईषदभिव्यक्तिर्भवति, ईषत् प्रतिफलनं भवति, तस्मात् तत्र सुखम् अनुभूयते इति सुखानुभवः उपपद्यते। किन्तु दुःखानुभवः कथम् उपपद्यते? तत्र सामग्री एव नास्ति। तदानीं दुःखसामग्रीविरहेण तदभावात्, तदभावादित्युक्ते दुःखानुभव अभावात्। एवं सति दुःखमहमस्वाप्सम् इति अनुभवः कथम् उपपद्यते इति चेत् तस्मात् पूर्वमेव सुखस्य च आत्मस्वरूपत्वेन नित्यत्वात्, सुखस्य आत्मस्वरूपत्वेन नित्यत्वात् सुषुप्तौ सुखम् एव अनुभूयते, सुखानुभवः उपपद्यते, किन्तु दुःखानुभवः तत्र नोपपद्यते। एवं सति दुःखमहमस्वाप्सम् इत्यस्य अनुभवस्य का गतिः इति चेत् शय्यादेरसमीचीनत्वेन च दुःखमित्युपचारात् दुःखमहमस्वाप्सम् इति प्रत्ययोपपत्तिः। दुःखमहमस्वाप्सम् इति प्रतीतिः कदा भवति? शय्यादेरसमीचीनत्वात्। यदा कदाचित् शय्या समीचीना न भवति, शय्यायां किञ्चित् असमत्वं भविष्यति, कदाचित् शय्या मृदुला न भवेत्, तदा अस्माभिः शरीरे क्लेशः अनुभूयते। अयं क्लेशः कदा अनुभूयते? सुषुप्तौ न अनुभूयते। सुषुप्तौ तु न ज्ञायते एव, किन्तु सुषुप्तेः पूर्वं वा, सुषुप्तौ गमनात् पूर्वं वा, सुषुप्तेः पश्चात् वा शरीरे व्यथा अनुभूयते। सुषुप्तेः पूर्वं वा पश्चात् वा अनुभूयमाना व्यथा एव सुषुप्तौ आरोप्यते। तदा अस्माभिरुच्यते दुःखमहमस्वाप्सम् इति। वस्तुतः दुःखानुभवः सुषुप्तौ नास्ति, तत्तु जाग्रदवस्थायामेव अस्ति। सुषुप्तिसमीपस्थायां जाग्रदवस्थायां यद्दुःखम् अनुभूयते तद्दुःखं सुषुप्तौ आरोप्य एवं व्यवहारः भवति। शय्यादेरसमीचीनत्वेन च दुःखम् इति उपचारात्, सुषुप्तौ दुःखमासीत् इत्येतत् उपचारमात्रम्। इत्युक्ते जाग्रद्दशायाम् अनुभूयमानं दुःखम् औपचारिकरूपेण उपचारात् सुषुप्तौ व्यवह्रियते। दुःखमहमस्वाप्सम् इति प्रत्ययोपपत्तिः। तस्मादयं प्रत्ययः दुःखमहमस्वाप्सम् इति प्रत्ययः उपपद्यते। यद्यपि सुषुप्तौ दुःखस्य सामग्री नास्ति, तथापि ईदृशः प्रत्ययः उपपादयितुं शक्यते। इति एकः पक्षः। अस्मिन् पक्षे सुषुप्तौ दुःखाभावः एव स्वीकृतः, किन्तु अन्यः अपि पक्षः पक्षान्तरेणापि प्रकारान्तरेणापि अस्य समाधानमुच्यते। अथवा तत् अग्रे पश्यामः, अग्रिमे पाठे विचारयामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः। हरिः ओम श्री गुरुभ्यो नमः।
हरिः ओम्।